श्रीकृष्णपरमात्मने नमः। दशकं 37 कृष्णावतार प्रस्तावम्। सान्द्रानन्दतनो हरे ननु पुरा दैवासुरे सङ्गरे त्वत्कृता अपि कर्मशेषवशतो एतेन याता गतिं तेषां भूतलजन्मनां दितिभुवां भारेण दूरार्दिता भूमिः प्रापविरिञ्जम् आश्रितपदं देवैः पुरैवागतैः। हा हा दुर्जनभूरिभारमतितां पादोनिधौ पादुकाम् एतां पालय हन्त मे विवशतां सम्पृश्य देवानिमान् इत्यादि प्रचुरप्रलापविवशाम् आलोक्य धाता महीं देवानां वदनानि वीक्ष्य परितो दद्यौ भवन्तं हरे। ऊजे चाम्बुजभूरमूनैसुराः सत्यं दरिद्र्यावचः नन्वस्या भवतां च रक्षणविदौ दक्षो हि लक्ष्मीपतिः। सर्वे सर्वपुरःसरा वयमिदो गत्वा पयोवारिधिं नत्वा तं सुमहे जवाद इति ययुः साकं तव आकेतनम्। ते मुग्धानिलशालि दुग्धजलदेः तीरं गताः सङ्गदा यावत् त्वत्पदचिन्तनैकमनसः तावत्सपादो जभूः। त्वत्वाचं हृदये निशम्य सकलान् आनन्दयन्नूचिवान् आख्यातः परमात्मना स्वयमहं वाक्यं तदाकर्ण्यताम्। जाने दीनदशामहं दिविशदां भूमेश भीमैर्नृपैः तक्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना। देवावृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्थमिति त्वदीयवचनं पादो जभूरूचिवान्। श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापिता स्वान्देष्वीशा गदेषु तावककृपा पीयूषतृप्तात्मसु विख्याते मधुरापुरे किल भवत् सान्निध्य पुण्योत्तरे धन्यां देवकनन्दनामुदवहद् राजास शूरात्मजः। उद्वाहावसितौ तदीयसहजः कंसोदसम्मानयन् येदौ सूततया गतपतिरथे व्योमोत्तया त्वद्गिरा अस्याः त्वाम् अधिदुष्टम् अष्टमसुदो हन्देदि हन्द ईरितः सन्द्रासासदु हन्तुमन्दिकगदां तन्वीं कृपाणीम् अधात्। गृह्णानच्चिकिरेषु तां कलमतिः शौरेशिरं सान्दनैः नो मुञ्चन् पुनरात्मजार्पणगिरां प्रीतोतयादो गृहान्। आद्यं त्वत्सहजं तदार्पितमपि स्नेहेन नाहन् असौ दुष्टानामपि देवा पुष्टकरुणा दृष्टा हि धीरे कथा। तावत् त्वन्मनसैव नारदमुनिः प्रोजे जभोजेश्वरं यूयं नन्वसुराः सुराश्च यदवो जानासि किं न प्रभो। मायावी स हरिः भवद्वदकृते भावी सुरप्रार्थनाद् इत्याकर्ण यदून् अदूनतनसौ शौरेश सूनून् अहन्। प्राप्ते सप्तभगर्भदाम् अहिपदौ त्वत्प्रेरणा मायया नीदे माधवारोहिणीं त्वमपि भो सच्युत्सुकैकात्मकः।
देवक्यां जठरं विवेशितविभो संस्तूयमानसुरैः सत्वं कृष्णा विदूय रोगपडलीं भक्तिं परां देहि मे।